प्रधानमंत्री ने श्री राजा राजेश्वरी स्वामी मंदिर में पूजा अर्चना की। ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः क्रविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः स्वरबोधमनाय नमः मनोन्मनाय नमः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म लोकाः समस्ताः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः क्रविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः स्वरबोधमनाय नमः मनोन्मनाय नमः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म लोकाः समस्ताः ईश्वरानुग्रह प्रसादते नमस्करोमि कात्यायनाय विद्महे शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते कल्पमानं प्रकल्पमानमुपकल्प्यं रब्धं श्रीदेवपदीयराजत्सम्भोगं भवता चित्रकेतुप्रभानाभान् संवहानं ज्योतिष्काकस्तेजस्वानाथवक्रस्तमन्नभितमन्नो रोदनाय लोकाः समस्ताः सुखिनो भवन्तु। ईश्वरानुग्रह प्रसादते नमस्करोमि कात्यायनाय विद्महे शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते कल्पमानं प्रकल्पमानमुपकल्प्यं रब्धं श्रीदेवपदीयराजत्सम्भोगं भवता चित्रकेतुप्रभानाभान् संवहानं ज्योतिष्काकस्तेजस्वानाथवक्रस्तमन्नभितमन्नो रोदनाय लोकाः समस्ताः सुखिनो भवन्तु। ईश्वरानुग्रह प्रसादते నరేంద్ర మోడీ గారికి అందరూ లేచి చప్పట్లతో స్వాగతం పలకాలని కోరుతా ఉన్నాం. పాట పనిచేయండి. మొదట